महालक्ष्मीर्महाकाली महाकन्या सरस्वती महासरस्वती देवी भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी स्वरलोकपरमाशक्तिर्मातृका जीवरूपिणी नित्या सर्वगतानन्ता नित्यानन्दा निरञ्जना नित्यप्रकाशिनी देवी स्वप्रकाशस्वरूपिणी त्रिपुरा भैरवी विद्या हंसा वागेश्वरी शिवा वाङ्मात्रा च महारात्रिः कालरात्रि त्रिलोचना महाकाली कपाली सा महागौरी तिलोत्तमा काली कराली विक्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपा च चामुण्डा लिङ्गधारिणी त्रैलोक्यविजया देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मीर्महालक्ष्मीर्मोक्षमार्गः प्रदायिनी उमा भगवती दुर्गा चण्डी दाक्षायणी परा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती च रमा देवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विद्रुपानन्तरूपिणी पञ्चभूतात्मिका वाणी पञ्चैका पञ्चरूपिणी शक्तिदा पूजिका पडित्कर्मुक्तिभुक्तिप्रलाम्बिका गायत्री साङ्ख्यसम्भूता सावित्री प्रणवामृता देवमाता सुरेशानी वेदकर्मात्मिका धृतिः सङ्ख्या जातिक्रिया व्यक्तिप्रकृतिर्मोहिनी महाम् यशविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी अकारादिक्षकारान्ता मातृका वर्णरूपिणी समाशान्ता च सावित्री गायत्री प्रणवाक्षरा शाकम्भरी वैष्णवी च सर्वदेव नमस्कृता नवदुर्गा विशालाक्षी करवीरनिवासिनी अब्जिका कौलिका शास्त्री वीणा पुस्तकधारिणी सर्वशक्तिस्त्रिशक्तिश्च ब्रह्म विष्णु शिवात्मिका इडा पिङ्गल मध्यस्था मृणालतनुरूपिणी यज्ञसेना ध्रुवा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजा ध्यानगोचरा सर्वतीर्थस्थिता सिद्धा भूपर्वतनिवासिनी वेदशास्त्र ब्रह्मरूपा षडङ्गपदविक्रमा शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी व्रतिनी मौनिका देवी ब्रह्माणी ब्रह्मचारिणी एकाक्षरपरा तारा तारका भयभञ्जनी ऋतम्भरा निराधारा निराकाराधिकाक्षरा राका कुहुरमावस्या पौर्णमासी महाधृतिः सिनिवाली विशालाक्षी रक्षोऽग्नि पुष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी जया च विजया चैव जयन्ती च पराजिता युद्धावहा महादेवी सर्वभूतनिवासिनी अयुतायुद्धरूपा च प्रशान्ता सर्वरूपिणी समुद्रवसनीशानी ब्रह्माण्डश्रोणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा शारदा शाङ्करी धारा सर्वशस्त्रास्त्रधारिणी गङ्गा सरस्वती वेणी यमुना नर्मदा तथा रक्ता पिता सिता शर्वा सर्ववर्णा निरेश्वरी गुर्वी कात्यायनी शुभ्रा समसारार्णवतारिणी कपिका कर्णिका शोणा मल्लिका नवमल्लिका कौशिकी चक्रिया देवी सबला चक्रिका स्थिता सर्वभक्त्यात्मिका पडित्तर्वी भक्तिर्विजयात्मिका दिग्वासा नववासा च कर्णिका कमलोद्भवा श्रीसुप्तलक्षणा देवी दुर्गा सुप्तप्रबोधिनी श्रद्धा मेधा धृति प्रज्ञा धारणा शान्तिरेव च श्रुतिस्मृतिर्धृतिर्धन्य वधिरेष्टा मनस्विनी विभक्ता वैष्णवी माया सर्वमाया प्रभञ्जनी महेन्द्री मानपुष्टाङ्गी महेन्द्रातालरूपिणी। अवस्थात्रयनिर्मुक्ता सर्वरोगविवर्जिता। येषणात्रयनिर्मुक्ता गुणत्रयविवर्जिता। योगज्ञानैकरं या च योगज्ञानपरायणा। त्रयी विश्वा विशोकाख्या वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती प्रिया। गौतमी गोमती गौरी नरहंस प्रवाहिनी। नारायणी प्रमाधारा जाह्नवी शङ्करात्मिका। व्याघ्रचर्म परिधाना नागयज्ञोपवीतिनी। निर्मासा भस्मदिग्धाङ्गी ब्रह्मकालस्वरूपिणी। विषयणा च विशालाक्षी छाया देवी सुरेश्वरी। चित्रघण्टा सुनन्दा श्रीर्मालिनी मनुसम्भवा। स्तम्भना स्तम्भिनी वीणा ब्राह्मिणी वारुणीकृति। मोहिनी द्वेषिणी घोराय घोरारुणरूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदूती महादूती स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्रार्धमात्राया ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दुर्जना दुर्जयाकारा कला षोडश संयुता। काश्यपी कमला देवी नाभिचक्रनिवासिनी। षडाधारस्थिता गुह्या देविका चक्ररूपिणी। आदित्या शर्वरी शुभ्रा शुम्भसुरनिवर्हणी। त्रिशिङ्खा विशिखा शुभ्रा कर्म निर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा शुद्ध ब्रह्मात्मिका बला। कृतब्रह्मा सुखाधारा सर्वचित्रस्वरूपिणी। मृतसञ्जीविनी देवी कामिनी कामवर्जिता। निर्वाणभाग्यदा देवी हंसिका कौशिकी क्षमा। अविद्यागुणिनी वेदा निर्गुणा खण्डिता सदा। सौमिनी वेदबीजाख्या शबला चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री शङ्किनी सोमसम्मता। सौत्रामिणी सदानन्दा पञ्चबाणप्रभञ्जनी। बाणशोणः सहस्राक्षी सहस्रभुजपादुका। सन्ध्यावली त्रिसन्ध्याख्या ब्रह्माण्डमीति धारिणी। राजिका रत्नमाला च कामधेनुर्गुरुक्रमा। चिन्तामणि रोषा देवी कर्णिका स्वर्णभूषणा। अश्वत्था वारुणी सेना काशिकामप्रभञ्जनी। पञ्चप्रणवरूपाध्या कान्ता काम्यत्तरानना। मन्त्रब्राह्मणविद्या च नादरूपा हविष्मती। अथर्वणा श्रुतिः शून्या कल्पना वर्जिता सती। सत्यज्ञात्री प्रभा मैत्री प्रकृति पार्वणा सती। अवर्णा पञ्चवर्णा च सुवर्णा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वधाराक्षरेश्वरी। हिरण्यवर्णा हद्मी सर्वोपद्रवनाशिनी। कैवल्यपदवी लेखा सूर्यमण्डलसंस्थिता। सोममण्डलमध्यस्था नक्षत्रं मण्डले स्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। सर्वसिद्धान्तमार्गस्था वर्णावर्णविवर्जिता। शतरुद्रा संहरन्ती सर्वसंहारकारिणी। चक्रिका चक्रमार्गस्था चक्रमार्गप्रवर्तिनी। कौलिकी वक्रकेशी च यक्षिणी षडिण्डपावनी। सुलभा पौरुषी पुष्टि सर्वसत्त्वप्रवर्तिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। पार्वती पौरुषी विद्या सर्वोपनिषदा स्थिता। त्रिकालज्ञानदा शान्ता नन्दिनी कमलासना। रक्षा शान्तिप्रदा देवी गन्धर्वी गन्धवाहिनी। अचिन्त्यलक्षणा गोत्रा नाम जात्यादिवर्जिता। सप्तमात्रा परिच्छिन्ना कैवल्यज्ञानदीपिका। व्योमकेशखिलाधारा पञ्चकोशविलक्षणा। पञ्चकोशात्मिका देवी परब्रह्मात्मिका भूषम्। जरा जया जयन्ती च लोकमाता प्रसूतिका। वाग्देवी भरणा कान्ता सर्वसामान्यसंस्थिता। उष्टाङ्गा च चतुष्षष्ठी गणिका विद्यया चिन्ता। कालिन्दी कर्षिणी श्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोणा वाराही च घराघरा। नारसिंही महोग्रास्या भक्तानां मृत्युनाशिनी। अन्तर्बहिस्थिता लक्ष्मीर्जरामरणनाशिनी। त्र्यम्बका च महामारी सोमसूर्याग्निलोचना। अदितिर्देव माता च सुमित्रा च सुयोलिका। अष्टप्रकृतिरिष्टा च विभ्रष्टा विकृतिकृती। दुर्भिक्षध्वंसिनी देवी सीता सत्यस्वरूपिणी। ख्यातिश्च भार्गवी देवी देवयाना तपस्विनी। शाकम्भरी महाघोरा गरुडोपरि संस्थिता। मन्त्रव्याकरणाकारा ज्योतिषशास्त्रस्वरूपिणी। इडा पिङ्गल मध्यस्था सुषुम्ना नाडिभेदिनी। कालचक्र प्रयुक्ता सा कालचक्र प्रवर्तिनी। वैशारदी मतिर्ज्येष्ठा श्रेष्ठा वै सर्वदीपिका। वैनासकी वरारोहा श्रेणी मौली च बर्बरा। जृम्भिणी जृम्भिणी जृम्बा गणिका मणिका परा। शरभा चन्द्रिका नन्दा सर्वव्याधि प्रभेषजा। देवकी देवशङ्काशा वारदी करुणाकरा। शाम्भवी सर्वसम्पन्ना सर्वपापप्रभञ्जनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्धमात्रा तथा सूक्ष्मा स्वगम्या च तथा परा। एकवीरा विशेषाख्या षड्वर्गाथ मनस्विनी। निष्कर्मा निष्कला लोका ज्ञाना कर्मात्मिका गुणा। सुसान्द्रानन्द सन्दोहा व्योमकेशा निरूपिणी। गद्यपद्यात्मिका वाणी सर्वलङ्कार संयुता। सामवेद पदन्यासा सत्कृता सत्कृता बला। षडर्क कर्कशाकारा सर्वतर्क विवर्जिता। आदिवर्णा सुवर्णाभा तपःसः पररूपिणी। ब्रह्मण्या ब्रह्म सन्ताना वासवक्त्या जनेश्वरी। पुराण न्याय मीमांसा धर्मशास्त्राङ्गमिश्रिता। वेदा वेदवती सर्वा हंसविद्याधिदेवता। विश्वेश्वरी जगद्धात्री जगन्निर्माणकारिणी। नारायणी महादेवी सर्वसत्त्वप्रवर्तिनी। हिरण्या बाहुरूपा सा हिरण्यपदसम्भवा। कैवल्यपदविपुण्य कैवल्यपदगोचरा। ब्रह्मसम्पत्तिरूपा सा हिरण्यपदसम्भवा। भरणावरणाधारा सर्वलोकप्रवर्तिका। एकाक्षरपरायुक्ता सर्वदोषप्रभञ्जनी। पाशाङ्गकुशधरा देवी वेणी वादाक्षसूत्रिका। कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना। एकमूर्तिस्त्रयी धारा मधुकैटभभञ्जनी। सर्वावासा सुवस्त्रा च बृहती जगती समा। छन्दस्त्रिष्टु प्रतिष्ठा च कल्याणी रक्षणात्मिका। चक्षुष्मती महाघोरा खड्गचर्मधरासिनी। छन्दस्त्रिष्टु प्रतिष्ठाङ्का कलमाशि करुणात्मिका। शिल्पविद्याश्रया देवी सर्वतो भद्रकारिणी। अचिन्त्यलक्षणा सिद्धा सूत्रभाषनितम्बिनी। सर्वविद्यार्थसम्पत्ति सर्वशास्त्रार्थमातृका। अकरादिक्षकारान्ता मातृका च लिपिक्रिया। स्वाहा स्वधा स्वरूपा च स्तोत्राक्षरविभूषिता। त्रयिविद्या सदानन्दा त्रयिविद्या सदाशिवा। सर्वज्ञा सर्वसाक्षी च प्रसन्ना च चराचर। अणिमादि गुणोपेता पराकाष्ठा परागतिम्। हंसयुक्त विमानस्था हंसारूढा शशिप्रभा। भावना वासना वित्ति प्रकृतिः कमलामला। तन्त्रितन्द्रि विचित्राङ्गी व्योमगङ्गा बलिप्रिया। वारुणी वरुणा वेशा रुद्यजुह्वामरूपिणी। महानन्द नदी पुण्य गङ्गा पुण्याङ्गनाश्रया। समाधिर्वारणा ध्येया श्रोतव्या श्रोत्रिया घृणिः। रामप्रिया महादेवी सुपसद्रा भृजारुणा। निपातारुन्धती जङ्घ्या सर्वमाता विशेषणी। आसिना च शयाना च तिष्ठन्ती धावतीति च। लक्ष्मीर्लक्ष्मीरूपा च स्वरूपा गणिकाकृतिः। एकरूपा तपोरूपा सुरूपा च तथा कृतिः। स्वराकारा निराकारा श्रीयुक्ता च विशेषतः। गम्भीरा गहना गुह्या योगलिङ्गाङ्गधारिणी। शेषवासुकि विश्रान्ता ब्रह्माण्डफलचञ्चला। करुणारुणसम्पत्तिः कीलका मन्त्रकीलका। शक्तिबीजात्मिका शर्वा मन्त्रा मन्त्रफलात्मिका। आग्नेयी पार्थिवी वायवी वारुणी व्योमकीतनुः। सत्यज्ञानात्मिकानन्ता ब्राह्मी देवी सनातनी। अविद्यावासिनी माया प्रकृतिर्मोहिनीति च। शक्तिराधारशक्तिश्च चिच्छक्तिश्चातिशक्तिका। वक्रा रौद्री महामारी मारीजमानरूपिणी। विरा विराजमानस्था सर्वमार्गप्रदायिनी। त्रिकालज्ञानसन्ताना त्रिकालज्ञानदायिनी। जाढापहा मृढा नीचा भवानी भवभञ्जनी। नानाज्ञप्तिस्मृतितज्ञा धात्री देवी त्रिलोचना। परचित्तविधानज्ञा विशेषगुणसंशया। हिरण्यकेशिनी देवी ब्रह्मसूत्रविचक्षणा। एकाद्ययुतपर्यन्ता वर्णमात्रात्मिका परा। मधुयज्ञा मधुमती मधुना सा मधुप्रिया। माध्वी महाभागा स्निग्धाङ्गी च तरस्विनी। ब्रह्म विष्णु शिवध्येया ध्यातव्या च विशेषतः। नाभौ अग्निशिखाकारा ललाटी चन्द्रसन्निभा। भ्रूमध्ये भास्कराकारा मुण्डकण्ठसधिस्थिता। कृत्तिकाद्यूढसंस्थाना काशिकामात्मिकात्मिका। विद्या विद्यात्मिका देवी पञ्चभूतात्मिकाक्षया। सर्वमन्त्राक्षरा बीजा सर्वकामप्रदायिनी। ब्रह्माण्डगर्भिणी देवी सप्तावर्णमातृका। वराजपुरुषा भद्रा कुमारी कुशलात्मिका। अचला विचला देवी शिवदोती शिवात्मिका। हिमविन्ध्याद्रिसंस्थाना कावेरी रश्मिसंमितः। योगनिद्रा महानिद्रा वनिताराधिता श्रिया। द्वासुर्पणाभिदारम्भा सर्वकामार्थदायिनी। अजपाना मया विद्या महालक्ष्मी सरस्वती। प्रसादैकाक्षरा देवी जीवन्ती जीवमातृका। आसुरी राक्षसी देवी कल्याणी कल्पनाकृतिः। पञ्चसामात्मिका देवी सप्तसामात्मिका तथा। उद्गिथोपासना रूपा पञ्चाग्निविधसाकृतिः। प्रेकाग्निचिद्धना चापि सर्वविज्ञेश्वरी तथा। भक्तिलभ्या महादेवी ज्ञानेनापि विशेषतः। सर्वरक्षा महामाया ऋषिदेव नमस्कृता। अष्टाष्टक महारूपा प्रत्यक्षाति प्रमातृका। वेदशास्त्र प्रभातीता मिथ्या प्रपञ्चवादिनी। सत्यप्रपञ्चवादाख्या विशोकाशोकनाशिनी। भौतिका भूतसूक्ष्माध्यायादिभूतादिदेवता। अधिलोकादिपञ्चाख्या पञ्चाख्या पञ्चसंहिता। उद्ग्राहिनी कला वेद्या चेतना चित्तरञ्जनी। एकसङ्ख्या परार्धान्ता सङ्ख्या सङ्ख्येयरूपिणी। समुद्रव्यो मध्यस्था व्योमबुद्धि समाश्रिता। वीणा सरस्वती देवी वैष्णवी विष्णुसम्भवा। वलितयः समायुक्ता भारती भरताश्रया। षड्ब्रह्मात्मिका देवी ज्ञानब्रह्म परात्मिका। कालिकेयी महारावा महोदधिजलाश्रया। वडवाग्नि मुखा देवी योगिनी योगदायिनी। महाभूता महामाया महाविद्या प्रदायिनी। पञ्चभूत महाग्रासा पञ्चभूताधिदेवता। सर्वप्रमाणसम्पत्ति सर्वापदनिवारिणी। ब्रह्माण्ड बहिरन्तस्था वर्णमात्राधिदेवता। महामाता महाभोक्त्री मङ्गला च समाश्रया। आर्या शिवकरा देवी प्रवरा परहेतुकी। हेतुकी हेतुमाला च त्रिशिखा पञ्चलोचना। सर्वाङ्गसमदाचारा मन्युहास्य परम्परा। गीता गाथा च चन्द्राभा सर्वातर्ज्योतिरूपिणी।